श्री विष्णु कवच स्तोत्रम्। अस्य श्री विष्णु कवच स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ओम केशवाय अंगुष्ठाभ्यां नमः। ओम नारायणाय तर्जनाभ्यां नमः। ओम माधवाय मध्यमाभ्यां नमः। ओम गोविंदाय अनामिकाभ्यां नमः। ओम विष्णवे कनिष्ठिकाभ्यां नमः। ओम मधुसूदनाय करतलकपृष्ठाभ्यां नमः। ओम त्रिविक्रमाय हृदयाय नमः। ओम वामनाय शिरसे स्वाहा। ओम श्रीधराय शिखाय वौषट्। ओम ऋषिकेशाय कवचाय हुम्। ओम पद्मनाभाय नेत्रत्रयाय वौषट्। ओम दामोदराय अस्त्राय फट्। भूर्भुवः सुवरोमीति दिग्बन्धः। ध्यानम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्णः उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभ्रः सदा पादौ पातु सरोजाङ्घ्रिः जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं मनानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नरकेशरी करो मे कालिकारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानाशां मे कर्णो केशीप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्री विष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं। पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्णः उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभ्रः सदा पादौ पातु सरोजाङ्घ्रिः जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं मनानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नरकेशरी करो मे कालिकारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानाशां मे कर्णो केशीप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिशो ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्री विष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं। पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे
कृष्णः उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभ्रः सदा पादौ पातु सरोजाङ्घ्रिः जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं मनानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नरकेशरी करो मे कालिकारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानाशां मे कर्णो केसी प्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिषु ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च आतु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्णः उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभ्रः सदा पादौ पातु सरोजाङ्घ्रिः जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं मनानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नरकेशरी करो मे कालिकारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानाशां मे कर्णो केसी प्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिषु ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च आतु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्णः उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभ्रः सदा पादौ पातु सरोजाङ्घ्रिः जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं मनानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नरकेशरी करो मे कालिकारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानाशां मे कर्णो केसी प्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आश्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिषु ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च आतु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं
सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्णः उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभ्रः पादौ पातु सरोजाङ्घ्रिः जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं मनानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नरकेशरी करो मे कालिकारातिः भुजो भक्तार्तिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानाशां मे कर्णो केशीप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिषु ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च आतु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्णः उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभ्रः पादौ पातु सरोजाङ्घ्रिः जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं मनानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नरकेशरी करो मे कालिकारातिः भुजो भक्तार्तिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानाशां मे कर्णो केशीप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिषु ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च आतु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्णः उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभ्रः पादौ पातु सरोजाङ्घ्रिः जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं मनानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नरकेशरी करो मे कालिकारातिः भुजो भक्तार्तिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानाशां मे कर्णो केशीप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिषु ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः
पिशाचाग्निज्वरेभ्यो मापद्भयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च आतु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्णः उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभ्रः सदा पादौ पातु सरोजाङ्घ्रिः जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं मनानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नरकेशरी करो मे कालिकारातिः भुजो भक्तार्तिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानाशां मे कर्णो केशीप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिषु ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च आतु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्णः उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभ्रः सदा पादौ पातु सरोजाङ्घ्रिः जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं मनानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नरकेशरी करो मे कालिकारातिः भुजो भक्तार्तिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानाशां मे कर्णो केशीप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिषु ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च आतु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं पूर्वतो मां हरिः पातु पश्चाच्चक्री च दक्षिणे कृष्णः उत्तरतः पातु श्रीशो विष्णुश्च सर्वतः ऊर्ध्वमानन्दकृत् पातु अधश्चारङ्गभ्रः सदा पादौ पातु सरोजाङ्घ्रिः जङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममावयः पातुं नाभिं मनानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नरकेशरी करो मे कालिकारातिः भुजो भक्तार्तिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्दो मे कंसमर्दनः नारायणो व्यानाशां मे कर्णो केशीप्रभञ्जनः कपोले पातु वैकुण्ठो जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे हरिलोचनः भ्रुवो मे पातु भूमिषु
ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिरो गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मापद्भयोऽवतु वामनः सर्वेभ्यो दुरितेभ्यश्च आतु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् इति श्री विष्णुकवचं श्रीनारायणार्पणमस्तु। ओम श्री नारायणाय नमः।